प्रतिष्ठान कुर्यान् सुदी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिम् समाधिस्थमू भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवं <SDSvine lps> समाधिस्थमूर्तिं भजे ज्ञानदेवम् सदा पण्ढरीनाथ पादाब्जभृङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वहेन्द्रायणी तीरभूमौ वसन्तम् महेन्द्रायणी तीरभूमौ वसन्तं समाधिस्थमूर्तिम् स्थ मूर्तिं भजे ज्ञानदेवं समाधिस्थ मूर्तिं भजे ज्ञानदेवम् रणे कृष्ण सुसंवादभूतो गीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतोक्त्या मूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् चिराभ्याससंयोगसिद्धेर्बलाढ्यो बृहद् व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्रकुड्यागतं रीतगर्वः निरीक्षाग्रकुड्यागतं रीतगर्वः समाधिस्थमूर्तिम् धिमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् क्वचित् तीर्थयात्रामिषेणेति नीत्वा

कराना कमल जाते आती सफू ध्वजी तोह पिता किया तो आरो आरती क्षमा सुंदर बड़ा हुए अजंती बारा नाभि कमल जा कमल ब्रह्म जाते स्थान ध सुहे का शाम सुंदर अगबा वं नाराण मुखा कमला जाते श्री मुखा जाते खाचिया कोटी लहले रादस्टो श्याम सुंदर रगला वेरा जंती मारा श्री जाता धडिता मुगूत जाता बेजिप्चवा अवशे त्रिहार ओर दे दे दा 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 एका जनार्दनी एका जनार्दनी देखिए फले तक रूप

Para de gritar. a la ¡No!

मुखे आपण सांगतो श्री कृष्ण शीघ्रता प्रश्न अर्जुन येची तेची ज्ञान वाटे वदता साचे तेची ज्ञान चोरे वाचे वदता साचे वयकले काळाचे नाही तया मुखे आपना सांगे तो श्री कृष्ण स्वामुखे अपना सांगे तो श्री विष्णु श्री गीता प्रश्न अर्जुन एक जनादने संशया सानुनी एक जनादने संशया सानुनी दरि माने ज्ञानेश्वरी सुहरी दृडा धरी माने ज्ञानी स्वामी के आपणा सांगतो श्री विष्णू स्वामी के आपणा श्री विष्णू श्री, श्री गीता प्रश्न अर्जूने